स्वाहा। सर्वासुर विनाशाचा सर्वदानव घातनी सर्वासधानी तथा स्वाहा। अनेक सहस्रचा अनेक सहस्रधारणी कौमारी च कन्या च कैशोरी यति यति स्वाहा। प्रौढा च प्रौढा च वर्धमाता फलवरदा महोदरी मोक्तकेशे घोररूपा महाबला स्वाहा। अग्नि ज्वालामुखी कालरात्रि तमस्विनी नारायणी भद्रकाली विष्णुमाया जलोधरी स्वाहा। शिवदूती काराली च अनंता परमेश्वरी कात्यायनी च सवर्ते प्रत्यक्षा ब्रह्मवादिनी स्वाहा। वागर्थापिव संपृक्तौ वागर्थापतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ स्वाहा। राम रामेति रामे मनोरामे रमे रमे सहस्रनाम तातुल्यम राम नामापरानने स्वाहा। हे रामा पुरुषोत्तमा नरहरे नारायण केशवा गोविंदा गरुडोध्या गुणभे दामोदर माधवा स्वाहा। हे कृष्णा कमलापते यदुपते सीतापते सुरपते वैकुंठाधिपते चराचरपते लक्ष्मीपते पाहि मां स्वाहा। अच्युतं केशवं राम नारायणं कृष्ण दामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिका वल्लभं जानकी नायकं रामचंद्रं भजे स्वाहा। मंदिरं मंदिरं चेतसा सुंदरं देवकी नंदनं संदधे विष्णवे विष्णवे शंखिनी चक्रणे रूपणी रागिणे जानकी जानये स्वाहा। वल्लभी वल्लभाय अच्युते आत्मने कंस विध्वंसने वंसने ते नमः स्वाहा। आदौ देवकी देवगर्भ जननं गोपी गृहे वर्धनं मायापूतं जीविताभरणं गोवर्धनोद्धारणं स्वाहा। कंसस्य छेदन कौरवादिहननं कुन्ते सुधापालनम् एतत् श्रीमद्भागवतं प्राणकथितं श्रीकृष्णलीलामृतं स्वाहा। हे रामा पुरुषो सतनामि प्रवक्ष्यामि शृणुध्वं गोल्नान्य सुसान्मातेण दुर्गा पीतां भवे सती स्वाहा। सती सती भवप्रीता भवानी भौमोचयादिनी चित्त छंद घंटा महातपा मनोभद्रहंकारा चित्तरूपा चिता सती स्वाहा। सर्वमंत्रवै संतं भम्मि भव्यं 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 सदां गति स्वाहा। साम्बती देव माता चा चिंतरतव्या सहस्र विद्या दक्ष कन्या दक्ष यज्ञ विनाशिनीं स्वाहा। पर्णानेक पर्णाचा पाटाला पाटलावती पाटंबर परिधानां कौलमंजन रंजनीं स्वाहा। अमेयः विक्रमा क्रूरा सुंदरी सुंदरी बंदुर्गा चा मातंगी मतंग मनपूजिता स्वाहा। ब्राह्मी माहेश्वरी चंद्री कौमारी वैष्णवी तथा चामुंडा च वारह लक्ष्मी स्फुरसाकृति स्वाहा। विमलोद कंसनी ज्ञाना बहुला बहुल प्रेमा च सर्वेश्वराभ्यां स्वाहा। बाणी हिरण्यगर्भाभ्यां स्वाहा। सचेपुरंद्राभ्यां स्वाहा। बाम बटुकाय स्वाहा। ह्रीं हनुमते स्वाहा। राधा कृष्णाभ्यां स्वाहा। लक्ष्मी नारायणाभ्यां स्वाहा। उमा महेश्वराभ्यां स्वाहा। सीतारामाभ्यां स्वाहा।